गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते चतुर्थ स्कंधे अथ अष्टाविंशो अध्यायः। श्री नारद उवाच। सैनिका भयनाम्नो ये बर्हिस्मन्देष्टकारिणः प्रज्वारकालकन्याभ्यां विचेरुर्वनिमिमाम्। त एकदा तु रभसा पुरञ्जनपुरीं नृप रुरुधुर्भौमभोगाढ्यां जरत्पन्नगपालिताम्। कालकन्यापि बुभुजे पुरञ्जनपुरं बलात्। ययाभिभूतः पुरुषः सद्यो निस्सारतामियात्। तयोपभुज्यमानां वै यवनाः सर्वतो दिशं द्वारभिः प्रवेश्य शुभ्रशं प्रादरयन् सकलां पुरीं। तस्यां प्रपीड्यमानायाम् अभिमानी पुरञ्जनः अवापौरुविधास्तापान् कुटुम्बी ममताकुलः। कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः। नष्टप्रज्ञो हतैश्वर्यो नष्टप्रज्ञो हृतैश्वर्यो गन्धर्वयवनैर्बलात्। विशीर्णां स्वपुरीं वीक्ष्य प्रतिकूलान् नादृतान् पुत्रान् पौत्रान् अनुगामात्यान् जायां चागतसौहृदाम्। आत्मानं कन्यया ग्रस्तं पञ्चालनरिदूषितां दुरन्तचिन्तामापन्नो न लेभे तत्प्रतिक्रियां। कामानभिलसन्दीनो यातयामाश्च कन्यया विगतात्मगतिस्नेहः पुत्रदारांश्च लालयन्। गन्धर्वयवनाक्रान्तां कालकन्योपमर्दितां यतुं हातुं प्रचक्रमे राजा तां पुरीं निकामतः। भयनाम्नो अग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः। ददाह तां पुरीं कृत्स्नां भ्रातुः प्रियचिकीर्षया। तस्यां सन्देह्यमानायां सपौरः सपरेच्छदः। कौटुम्बिकः कुटुम्बिन्या उपातप्यत सान्वयः। यवनोपरुद्धायतनो प्रस्तायां कालकन्यया पुर्यां प्रज्वारसंसृष्टः। पुरपालोऽन्वतप्यत न शेके शोभितुं तत्र। पुरकृच्छोरुवेपथुः गन्तुमिच्छत्ततो वृक्ष कोटरादिवसानलात्। शिथिलावयवो यर्हि गन्धर्वैर्हृतपौरुषः। यवनैररिभिराजन् नपुरुद्धो रुरोदः। दुहित्रः पुत्रपौत्रांश्च जामिजामातृपार्षदान् स्वत्वावशिष्टं यत्किञ्चित् गृहकोशपरिच्छदम्। अहं ममेति स्वीकृत्य गृहेषु कुमतिर्गृही। दधमौ प्रमदयादीनो विप्रयोग उपस्थिते। लोकान्तरं गतवती मय्यनाथा कुटुम्बिनी। वर्तिष्यते कथं त्वेषा
बालकान् अनुशोचते न मय्यनासिते भुङ्क्ते नाश्नाते स्नाति मत्परा मयि रुष्टेषु सन्त्रस्ता भर्त्सिते यत् वाग्भयात् प्रबोधयति मां विज्ञं व्युष्टे शोककर्षिता वर्धमयि तद्ग्रहमेधीयं वीरशूरपि नेष्यति कथं नु दारकादीना दारकीर्वा परायणा वर्तिष्यन्ते मयि गते भिन्ननाव इवो दधौ एवं कृपणया बुद्ध्या शोचन्तमतदर्हणं ग्रहीतुं कृतधीरेणं भयनामाभ्यपद्यत पशुवद्यवनैरेष नीयमानः स्वकं क्षयम् अन्वद्रवन्ननुपथाः शोचन्तो भ्रशमातुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरी विषीणा प्रकृतिं गता विकृष्यमाणः प्रसभं यवनेन बलीयशा नाविन्दत्तं साविष्टः सखायं सुहृदं पुरः तं यज्ञोपसभोनेन संज्ञप्तायेद दयालुना कुठारैश्चच्छिदुः क्रुद्धा स्मरन्तोमीवमस्य तत् अनन्तपारे तमसि मग्नो नष्ट स्मृतिः समाः शाश्वतीरनुभूयार्ति प्रमदासङ्गदूषितः तामेव मनसा गृह्णन् बभूव प्रमदोत्तमा अनन्तरं विदर्भस्य राजसिंहस्य वेश्मनि अनन्तरं विदर्भस्य राजसिंहस्य वेश्मनिः उपये मे वीर्यपणां वैदर्भीमलयध्वजः युधि निर्जित्य राजन्यान् पाण्डयः परपुरञ्जयः तस्यां सा जनयाञ्चक्र आत्मजामसितेक्षणं यवीयसः सप्तसुतान् सप्तद्रविणभूभृतः एकैकस्याभवत्तेषां राजन्नर्बुदमर्बुदं भोक्ष्यते यद्वंशधरैर्महीमन्वन्तरं परम् अगस्त्यः प्राग्दुहितरम् उपये मे धृतव्रतां यस्यां दृढच्युतो जात इत्थमबाहात्मजो मुनिः विभज्य तनयेभ्यां क्षमां राजर्षिर्मलयध्वजः आरिराधैषुः कृष्णं सजगाम कुलाचलम् हित्वा ग्रहान् सुतान् भोगान् वैदर्भीमदिरेक्षणा अन्वधावत् पाण्येशं ज्योत्स्नेव रजनीकरं तत्र चन्द्रवसा नाम ताम्रपर्णिवटोदका तत्पुण्यसलिलैर्नित्यम् उभयत्रात्मनो मृजन् कन्दाष्टिभिर्मूलफलैः पुष्पपर्णैस्तृणोदकैः वर्तमानः शनैर्गात्र कर्षणं तप आस्थितः शीतोष्णवातवर्षाणि क्षुत्पिण्डोदकैर्मुखम्
पिपासे प्रिया प्रिये सुख दुःखे इति द्वन्द्वान्ये जयत समदर्शनः तपसा विद्यया पक्व कषायो नियमैर्यमैः युयुजे ब्रह्मण्यात्मानं विजिताच्छानिलाशयः आस्ते स्थाणुर्वैकत्र देव्यं वर्षशतं स्थिरः वासुदेवे भगवती नान्वद्वहनं रतिं वासुदेवे भगवती नान्यद्वेदोद्वहन् रतिं सव्यापकतया आत्मानं व्यतिरेक्ततयात्मनि विद्वान् स्वप्न इवामर्श साक्षिणं विररामः साक्षाद् भगवतोक्तेन गुरुणा हरिणा नृप विशुद्धज्ञानदीपेन स्फुरता विश्वतो मुखं परे ब्रह्मणि चात्मानं परं ब्रह्म तदात्मनि वीक्षमाणो विहायेक्षाम् अस्मादुपररामः पतिं परमधर्मज्ञं वैदर्भीमलयध्वजं प्रेम्णा पर्यचरधित्वा भोगान् सा पतिदेवता चिरवासाव्रतक्षामा बेडीभूतशिरोरुहा बभाव पतिं शान्ता शिखा शान्तमिवानलम् अजानति प्रियतमं यदोपरतमङ्गना सुस्थिरासनमासाद्य यथा पूर्वमुपाचरत् यदा नोपलभेताङ्घ्रावूष्माणं प्रपत्युर्अर्चति यदा नोपलभेताङ्घ्रावूष्माणं पत्युरर्चति आसीत् संविघ्नहृदया यूथभ्रष्टा मृगी यथा आत्मानं शोचति दीनम् अबन्धुं वेक्लवाश्रुभिः स्तनावासिच्य विपिने सुस्वरं प्ररुरोध सा आत्मानं शोचति दीनं बन्धुं विक्लवाश्रुभिः स्तनावासिच्य विपिने सुस्वरं प्ररुरोध सा उत्तिष्ठोत्तिष्ठ राजर्षे इमामुदधि मेखलां दस्युभ्यः छत्रबन्धुभ्यो बिभ्यतीं पातुमर्हसि एवं विलपति बाला विपिनेऽनुगता पतिं पतिता पादयोर्भर्तु रुदत्य शून्यवर्तयत् चितिं दारुमयीं चित्वा तस्यां पत्युः कलेवरम् आदिप्य चानुमरणे विलपन्ति मनोदधे तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान् सान्त्वयन् बलगुना साम्ना तामाह रुदतीं प्रभो। श्री ब्राह्मण उवाच का त्वं कस्यासि को वायं शयानो यस्य शोचसि जानासि किं सखायां मा एनाग्रे विचचर्थः अपि स्मरसि चात्मानम् अविज्ञात सखं सखे हित्वा मा पदमन्वेक्षन् भौमभोगरतो गतः हंसावहं च त्वं चार्ये सखायौ मानसायनौ अभूता मन्तरावौ कः
सहस्रपरिवत्सरान् स त्वं विहाय मां बन्धो गतो ग्राम्यमतिर्महीं विचरन्पदं द्राक्षीः कयाचिन्निर्मितं स्त्रिया पञ्चारामं नवद्वारम् एकपालं त्रिकोष्ठकं षट्कुलं पञ्चविपणं पञ्चप्रकृतिस्त्रीधवं पञ्चेन्द्रियार्था आरामा द्वारः प्राणानौ प्रभो तेजोवन्नानि कोष्ठानि कुलम् इन्द्रियसङ्ग्रहः विपिणस्तु क्रियाशक्तिर्भूतप्रकृतिर्व्यया सत्यधीशः पुमांस्त्वत्र प्रविष्टो नावबोध्यते तस्मिंस्त्वं रामया स्पृष्टो रममाणो श्रुतिस्मृतिः तत्सङ्गादिदृशीं प्राप्तो दशां पापीयसीं प्रभो न त्वं विदर्भदुहिता नायं वीरासुहृत्तव न पतेस्त्वं पुरञ्जन्या रुद्धो नवमुखे यया माया हि सा मया सृष्टा यत् पुमांसं स्त्रियं सतीं मन्यसे नो भयं यद्वै हंसौ पश्यावयोर्गतिम् अहं भवान् चान्यस्त्वं त्वमेवाहं विचक्षुभोः ननौ पश्यन्ति कवयश्छिद्रं जातुमनागपि यथा पुरुष आत्मानम् एकमादर्श चक्षुषो द्विधा भूतं वेक्षेत तथैवान्तरमावयोः एवं सामानसो हंसो हंसेन प्रतिबोधितः स्वस्थस्तद्व्यभिचारेण नष्टामाप पुनः स्मृतिं बर्हिषमन्येतदध्यात्मं पारोक्षेण प्रदर्शितं यत् परोक्षप्रियो देवो भगवान् विश्वभावनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे पुरञ्जनोपाख्याने अष्टविंशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पितम्। सुखदेव जी महाराज की जय, व्यास जी महाराज की जय, अपने गुरु माता पिता की जय, आज के आनंद की जय। जय जय श्री सीताराम, जय जय श्री राधे।